सर्वेभ्यो नमो नमः। संस्कृत सप्ताह महोत्सवस्य उपलक्ष्ये आयोजितायां प्रार्थनासभायाम् उपस्थिताः अस्माकं विद्यालयस्य प्रधानाचार्या, उपप्रधानाचार्या, अध्यापकः, अध्यापिकाः, सहपाठकाः च सर्वेषाम् अहं वेदिका दशमी कक्षायाः छात्रा शब्दसुमेने स्वागतं सुस्वागतं करोमि। अद्यतन सभायाः शुभारम्भ प्रार्थनाया कुर्मः। प्रार्थना सभा सावधान, प्रार्थना सभा विश्राम, प्रार्थना सभा सावधान। करबद्धपूर्वकं नेत्र निमील्य प्रार्थना आरभन्तु। School, stand at ease. Attention, stand at ease. विद्यालये एतेषां जन्मदिनम् अस्ति। तान् निवेदयामि यत् मञ्चस्य उपरि आगच्छन्तु इति। शुभ जन्मदिने तव हे सकलं
अधुना सरस्वती वंदनां गीतं च प्रस्तुतं कुर्वन्ति विद्यालयस्य छात्राः। सरल भाषा संस्कृतं सरस भाषा संस्कृतं सरस सरल मनोज्ञ मंगल देव भाषा संस्कृतं मधुर भाषा संस्कृतं मृदुल भाषा संस्कृतं मधुर मनोहर मृदुल्य भाषा संस्कृतं यस्य वाचिकं सर्वमानयम् भुवनं यस्य वाचिकं सर्वमानयम् आहार्यं संहितारादि तं वन्दे सात्विकं शिवम् सुप्रभातम्। आदौ अन्ताराष्ट्रियवार्ताः प्रवाचिका प्रियन्। ब्रिक्स-देशेषु डोनाल्ड ट्रम्पस्य अधिकभीषणानां निराकृत्य ब्राजील राष्ट्रपतिना प्रति उत्तरं दत्तम्। सऊदी एयरलाइन्स तथा आकाश एयर विमान कंपन्यों काशीकोट विमानस्थानकं प्रति सेवा प्रारब्धे। अधुना काश्चन राष्ट्रियवार्ताः। श्री प्रधानमन्त्री नरेन्द्र मोदी कर्णाटक राज्यं प्रति गच्छेत्। असौ बेंगलुरु नगरे अनेकासां विकासपरियोजनानाम् उद्घाटनं कुर्यात्। वन्दे भारत एक्सप्रेस इतःखेभ्यः रेलनाभ्यः हरितध्वजं प्रदर्शयेत्। जम्मू कश्मीरे कुलगाम जनपदस्थे कानन क्षेत्रे अखाल इत्यत्र प्रवर्ते प्रतिद्वन्द्वे द्वौ सैनिकौ वीरमृत्युं प्राप्तौ। लांस नायक पदीयः प्रीतपाल सिंह, सैनिकः श्री हमेन्द्र सिंह च एतौ। अधुना क्रीडावार्ताः प्रवाचका संस्कृति। नम्रता बात्रा वुशु क्रीडायां चीनदेशस्य चेङ्गडू नगरे विश्वक्रीडायां भारताय प्रथमं पदकं प्रदत्तम्।
भारतस्य टेस्ट् क्रिकेट् दल नायकः शुभमन् गिल जुलै मासस्य ICC पुरुषेषु मासस्य उत्तमः क्रीडकत्वेन नामाङ्कितः। एषः गिल इत्यस्य चतुर्थः क्रीडकसम्मानः अस्ति। सम्प्रति विद्यालयवार्ताः। अस्माकं विद्यालये गतसप्ताहे देशभक्तिगीतप्रतियोगिता आयोजिता आसीत्। तस्याः प्रतियोगितायाः विजेता भगतगृहम् आसीत्। अस्माकं विद्यालये गतशुक्रवासरे त्रिवर्णः रङ्गोली निर्माणप्रतियोगिता अपि आयोजिता आसीत्। तत्सहितम् अस्माकं विद्यालये अनिवार्यतया त्रिवर्णः रक्षासूत्रनिर्माणस्पर्धा आसीत् तथा छात्राः सुन्दरं रक्षासूत्रं कृत्वा स्वस्य सृजनशीलतां प्रदर्शितवन्तः। अधुना सम्प्रति मौसमवार्ताः। अद्य पुणेनगरस्य मौसमः उष्णः भविष्यति। आकाशे मेघाः अल्पाः भविष्यन्ति। वृष्टेः सम्भावना वर्तते। वायुः मन्दं प्रवहन्ति तथा अधिकतमं तापमानं 26°C अस्ति वा न्यूनतमं तापमानं 24°C अस्ति। धन्यवादः। अधुना सुभाषितं प्रस्तुतम् अहं श्रुतिं तथा सुभाषितस्य अर्थं वक्तुं क्षितिजाम् आकर्षयामि। सुप्रभातं। मम नाम श्रुति अस्ति। अहम् एकं सुभाषितं वदामि। सलीलं सुधा मधुरितं पवनोऽपि गन्धवाहि चरितं विकल्पलितं धर्मो दयावगाहि यत् प्राङ्गणं शबलितं कौतुक अर्थ है जहाँ की हवा सुगंधित है, पानी अमृत समान है, जहाँ नागरिकों की विविधता है, सभी का धर्म एकनिष्ठ प्रेम एवं दयाभाव से परिपूर्ण है तथा जहाँ की भूमि अनेकता में एकता वाली गंगा जमुना संस्कृति को दर्शाती है, ऐसे अपने भारत देश की मैं सदा वंदना करती हूँ। धन्यवाद। धन्यवादः। अधुना नूतन शब्दं प्रस्तोतुम् अहं तनीषाम् आकारयामि। सुप्रभातम्। अहं तनीषा। अद्यतनीयः नूतनः शब्दः अस्ति स्वाधीनः। अस्य संस्कृत अर्थ स्वतन्त्रता अस्ति। तस्य शब्दस्य कानिचन पर्यायाणि सन्ति। विमुक्तः, उन्मुक्तः, निरंकुश, मुक्तः इत्यादि। इसका हिंदी में अर्थ है आज़ादी। इट्स मीनिंग इन इंग्लिश इज इंडिपेंडेंस और फ्रीडम। अस्य वाक्य प्रयोगः एकदा सुभाष चंद्र बोस महोदय अवदत् रक्तं ददातु अहं भवन्तं स्वतंत्रतां दास्यामि। इसका हिंदी वाक्य एक बार सुभाष चंद्र बोस जी ने बोला था, तुम मुझे खून दो और मैं तुम्हें आज़ादी दूंगा। इट्स इंग्लिश सेंटेंस, once Mr. Subhash Chandra Bose said, give me blood and I'll give you your freedom. धन्यवादः। अधुना संस्कृतभाषायाः महत्त्वम् इति विषयं प्रस्तुतम् अहं सौम्यां निवेदयामि। संस्कृतं जननी भाषा, संस्कृतं भारतस्य धाम, संस्कृतं जीवने नित्यं वयं रक्षामहे सदा। नमो नमः सर्वेभ्यः। मम नाम सौम्या। अद्य संस्कृत दिवसोपलक्ष्यम् अहं संस्कृत भाषायाः महत्त्वं वदामि। संस्कृत भाषा अस्माकं प्राचीनतमा भाषा अस्ति। सा भाषा देववाणी तथा सुरवाणी अस्ति इति कथ्यते। वेदः, उपनिषदः, रामायणं, महाभारतं, भगवद्गीता सर्वे ग्रन्थाः संस्कृत भाषायां लिखितमस्ति। सर्वेषां भाषाणां जननी संस्कृतं स्मृता। सर्वे जनाः जानन्ति संस्कृत भाषा धार्मिक विषये उपयुक्ता, किन्तु न केवलं धार्मिक विषये अपितु विज्ञानं, गणितं, आयुर्वेदः, योगः इत्यादिषु विषयेषु उपयुक्ता अस्ति। संस्कृत भाषा अस्माकं संस्कृति अस्ति। भारते प्रतिवर्षं श्रावण पूर्णिमायाः दिने संस्कृत दिवसः आयोज्यते। एषः दिवसः पाणिनि, पतञ्जलि तथा कात्यायन इत्यादयः संस्कृत पंडितानां सन्मानार्थं समर्पितः। अस्मिन् दिवसे विद्यालये तथा च महाविद्यालये संस्कृत गोष्ठिः, भाषणानि, प्रतियोगिता च आयोजयन्ति। वयं सर्वेपि संस्कृत दिनस्य कृते अत्र उपस्थिताः स्मः। अस्माभिः अपि संस्कृत भाषायाः संवर्धनं कर्तव्यम्। केचन जनाः वदन्ति संस्कृतं कठिनम् अस्ति, क्लिष्टा भाषा अस्ति, किन्तु एकं गीतम् अस्ति। सुरससुबोधा विश्वमनोज्ञा, ललितहृदया रमणीया,
नैव क्लिष्टा न च कठिना। एषा भाषा तु अमृतवाणी अस्ति, कठिना तु नास्ति। संस्कृत भाषा सरला अस्ति। एषा भाषा आधुनिक जीवनस्य मार्गदर्शिका अपि अस्ति। अद्य अपि संस्कृत भाषाया अध्ययनम् अनेके छात्राः कुर्वन्ति। विदेशे अपि जनाः संस्कृतेन वार्तालापं कुर्वन्ति। अद्य श्रावण पूर्णिमा संस्कृत दिवसः तथा रक्षाबन्धनम् उत्सवः अस्ति। एषः पर्वः केवलं रक्षाया चिह्नं न, अपितु स्नेह, विश्वास, श्रद्धा, सौहार्दं च इत्येषां मूल्यस्य प्रतीकम्। रामायणे अपि लक्ष्मणेन सीतायै रक्षासूत्रं बद्धम्। इतिहासे द्रष्टुं शक्यते यत् कृष्णः द्रौपदी रक्षां दत्तवान् यदा सा सङ्कटे आसीत्। भ्राता च रक्षको नित्यं, भगिन्याः परं बलम्। तयोः स्नेहसम्बन्धोऽयं शतजन्मानि शोभते। धन्यवाद। देशभक्ति भावना परस्परम् एकां लघुनाटिकां प्रस्तोतुम् अहं शाश्वतं ज्योतिरादित्यं च निवेदयामि। आइए देखते हैं देशभक्ति भावना जागृत करने के लिए वाली एक संस्कृत लघु नाटिका, जिसमें भगत सिंह ने अपने साथियों के साथ देश के लिए खुशी खुशी प्राणों की आहुति दे दी। वही प्रसंग आपके सामने प्रस्तुत है। भगत सिंह न्यायालये तुभ्यं तव मित्रेभ्यश्च फांसी इति प्राणदण्डस्य आज्ञा प्रदत्ता। एतत्तु महद्हर्षस्य विषयः अस्ति। What? तुभ्यं प्राणदण्डः प्रदत्तः, तर्हि त्वम् आनन्दायते। अधुना तव आयुः किमस्ति? अस्मिन् वयसि तु मनुष्याः नवीनानि स्वप्नानि पश्यन्ति, तासां पूरीकरणाय प्रयत्नायुते। स्वप्नानि तु बाल्यकाले एव पश्यम्। एतत् दृश्यते त्वाम्। एषा मृत्तिका, एतत् तव स्वप्नं किम्? एषा मृत्तिका सामान्या नास्ति। एषा जालियन् बागस्य मृत्तिका वर्तते। अस्मिन् मम देशवासी जनानां लहु अस्ति, अतएव अहं सर्वदा सार्धे स्थापयामि। अनेन कारणेन एव एषा मृत्तिका मम स्वप्नानि, मम लक्ष्यम्, अन्यत् मम स्वाभिमानं च प्रतिफलम् अनुस्मार्यते। तस्य अभिधानं स्वाधीनता वर्तते। तुभ्यं किं प्रतीयते? तव फांसी इति प्राणदण्डेन स्वतंत्रता मिलिष्यति। जब बहता खून शहीदों का, तकदीरें पलटी कौमों की। अहं जानामि मम समर्पणम् एवमेव व्यर्थं न गमिष्यति। देखो भगत सिंह, you are a good human being. एकवारम् अस्माकं सर्वकार्य क्षमापत्रं लिखित्वा देहि। अहं पूर्णं प्रयासं करिष्यामि यत् भवतां फांसीदण्डं वर्जयेत्। अहं यदा 3 वर्षीयः आसम् तदा मम पितृव्यः स्वर्णसिंहः स्वप्राणान् अत्यजत्। यदा मम गुरुः कर्तारसिंहः अपि मृत्युञ्जयः अभूत् तस्मिन् समये अहम् 8 वर्षीयः एव आसम्। यः बालकः अस्मिन् समराङ्गणे पोषितः पालितश्च। तर्हि भवान् एतत् विचारितुमपि कथं शक्यते? किम् अहं प्रार्थनापत्रं सर्वकार्ये प्रदास्यामि? श्वः 7:30 भवते फांसीदण्डं दास्यति। अद्य रात्रिपर्यन्तं भवान् स्वविचारान् परिवर्तयिष्यति चेत् वक्तव्यम् अहं व्यक्तिगतम् एव परिचर्चां करिष्यामि। दिल से निकलेगी न मरकर भी वतन की उल्फत। मेरी मिट्टी से भी खुशबू ये वतन आएगी। भगत सिंह, अगर कोई तुम्हारी आखिरी इच्छा हो तो बोलो। सरफरोशी की तमन्ना अब हमारे दिल में है। देखना है जोर कितना बाजुए कातिल में है। वक्त आने दे बता दे ए तुझे ए आसमां। हम अभी से क्या बताए क्या हमारे दिल में है। इनकलाब जिंदाबाद। वन्दे मातरम्, वन्दे मातरम्, वन्दे मातरम्, वन्दे मातरम्, वन्दे मातरम्, वन्दे मातरम्।
गुड मॉर्निंग डियर स्टूडेंट्स एंड टीचर्स। बहुत ही अच्छी असेंबली प्रेजेंट की है संस्कृत डिपार्टमेंट ने। अ बिग हैंड फॉर ऑल द स्टूडेंट्स एंड द टीचर्स। It is really appreciable that despite their busy schedule, despite their corrections and the workload, the teachers found time to train these children and the children spoke so fluently. हम तो शायद बोल भी नहीं पाते इतनी बढ़िया संस्कृत, but one can really appreciate the effort that has been put in by the teachers, and I'm sure they'll be able to encourage more and more students to become so fluent in this language that is actually ours.